तवेदसे सुनवामसो ममराति यतो निदहात वेदः सनः परशरद दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निहेतामर्णां तवसार्जुनन्ते मयूरोधनीं करमूले जुष्टान् दुर्गान् देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः अग्ने त्वं वारयानं यो अस्मान् स्वस्तिभरत दुर्गाणि विश्वान् ओश्च व्रत्वे बौलानवर्वे वातोकायतनयाय शन्योः विश्वानिनो दुर्गः जातवेदस्यन्नामादुरितादिवृषे अग्ने अत्र वन्मनसा गृह्णानो अस्माकं भूत्यभिधातनूनाः प्रथनादितकं सावानमग्रमग्नमुं वेमवरमस्सदस्तादो सनं परशतत दुर्गाणि विश्वाञ्चामद्देवोदुरितादिग्निः रत्नोशकमेड्डोद्बरे सनाच्चवोदानं वत्सदस्ये स्वाञ्चा आग्ने धर्मं विप्रे स्वासभ्यन्ततो मायस्व गोवर्जुष्टमेव निषक्तन्तवेन्द्रो विष्णोर्नन्दरेव नाकस्य वृष्टमविसम्मसानो वैष्णवेन्द्रो वयमाधेन्तां कात्यायनाय विद्महे कन्याकुमारीधीमहि तन्नो दुर्गप्रचोदयात् देवीं वाचवदन्तदेवाः तां विश्वरूपा पशवो वदन्ते सा नो मन्द्रे शमोर्जन्तुहानादेनुर्वागस्मानुपतिष्ठुतेतो यद्वाग्वदन्त्यविदेधनानि राष्ट्रे देवानां यशसातमन्त्रा चतस्रहोर्जन्दुदेहपयागुंसे क्वस्विदस्याः परमञ्जगाम अनन्तानन्तादन्मितां महीं यस्यां देवादुर्बोधनानि एका अक्षरां जपदागुं षट्पदाञ्च वाचं देवा उपदीवन्ति विश्वे वाचं देवा उपदीवन्ति विश्वे वाचं गन्धर्वा वशो मनुष्याः वाजीमा विश्वा भुवनान्यर्पिता सा नोऽहं शतामन्त्रपत्नी वागक्षरं प्रथमचारुतस्य वेदानां माता अमृतस्य नाभिः सा नो जुषाणोपयज्ञमागादो अवन्ते देवे सुहवानेऽस्तु यां ऋषयो मन्त्रकृतो मनीषिणः अन्वेच्छन् देवादवसाश्रमेण तां देवीं वाचिकं हविषा यजामहे सा नो ददासु हृदस्य लोके चत्वारि वा परिमिता पदानि तानि विदुर्ब्राह्मणाय मनीषिणः गुहात्रीणि निहितानीङ्गयन्ते तुर्यं वाचो मनुष्या वदन्ते लक्ष्मीं क्षीरसमुद्ररातनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटां जलाब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना वरदाश्रमे महादेव्येत विद्महे विष्णुपत्नीत धीमहि तन्नो महालक्ष्मी प्रचोदयात् सरसिजनिलये सरोजहस्ते धवळतराङ्कुशगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनबोधिप्रसीदमख्यं विष्णुपत्नीं च मां देवी माधवे माधवप्रियां विष्णोर्प्रियसखीं देवी नमाम्यच्युतवल्लभां महादेव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो महालक्ष्मी प्रचोदयात् या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नमः शान्ताय दिव्याय सत्यधर्मस्य